अस्माकं पाठः लघुशब्देन्दु ग्रन्थस्य पाठः चलन् आसीत्। यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः सः तदर्थः नीतोपस्थितिकः। अत्र उच्चरित प्रातिपदिक निष्ठ व्याप्यता निरूपित व्यापकतावत् उपस्थिति विषयी भूतो अर्थः प्रातिपदिकार्थः इति अथवा प्रातिपदिक उच्चारण निष्ठ व्याप्यता निरूपित व्यापकतावत् उपस्थिति विषयी भूतो अर्थः प्रातिपदिकार्थः। एतस्य समन्वयः तत्र अस्माकं यथा भवति राम एतस्य अर्थधातुप्रत्ययः प्रातिपदिकम् अनेन प्रातिपदिकसंज्ञा उत वा व्युत्पत्तिपक्षे कृत्तद्धितसमासाश्च अनेन सूत्रेण प्रातिपदिकसंज्ञा यस्मिन् प्रातिपदिके उच्चारिते प्रातिपदिकसंज्ञकस्य रामशब्दस्य उच्चारणे सति यस्मिन् प्रातिपदिके उच्चारिते रामिति प्रातिपदिकपदवतः उच्चारिते यस्य अर्थस्य राम रामत्व पुंस्त्व पुंस्तत्व समवायादि रूप अर्थस्य नियमेन अव्यभिचारेण उपस्थितिः बोधः सः सर्वोऽपि अर्थः नियतोपस्थितिकः अर्थः भवति इति श्रुतं। तत्र किमस्ति सामान्यतया उच्चरित प्रातिपदिकनिष्ठायाः व्याप्यता वर्तते तादृशव्याप्यतानुरूपिताया व्यापकता तादृशव्यापकतावदुपस्थितिः भवति यस्य अर्थस्य तादृशोपस्थितिविषयी भूतोऽर्थायाः स एव अस्माकं प्रातिपदिकार्थः इति उच्यते। तदानीम् उच्यते प्रातिपदिकजन्य उपस्थितिविषयत्वञ्च यतो हि यस्मिन् काले प्रातिपदिकस्य उच्चारणं भवति तस्मिन्नेव काले उपस्थितिः किञ्चित् विलम्बेन जायते इति कृत्वा चन्द्रकलायाम् आचार्येण लिखितं प्रातिपदिक उच्चारण कालानंतर कालत्व व्यापक उपस्थिति विषयत्वं प्रातिपदिकार्थत्वं प्रातिपदिक उच्चारणानन्तरं यावच्छ्रण समूहेन अर्थाव्यक्तिर्भूतावान् प्रातिपदिक उच्चारण उपस्थिति मध्ये तावान् यः कालः तादृक्षण समूहः तत्र व्यवधानेन अस्माभिः अवश्यमेव सोढव्यः भवति इति अस्माकम् आचार्येण एवं निरूपणं कृतं। तथा च अस्माकं सामान्यतया अर्थः आगच्छति उच्चरित प्रातिपदिक नित्य व्याप्यता निरूपित व्यापकतावदुपस्थिति विषयी भूतोऽर्थः प्रातिपदिकार्थः इति अस्माकम् एकः खलु पक्षः। तदानीं कथयति प्रातिपदिक उच्चारणनिष्ठ व्याप्यता निरूपित व्यापकतावदुपस्थिति विषयी भूतोऽर्थः प्रातिपदिकार्थः यतो हि सामान्यतया नियतोपस्थितिकः इत्यत्र बहुव्रीहि समासः तत्र तस्य विग्रह नियता उपस्थितिः यस्य सः नियतोपस्थितिकः नीपूर्वक यम धातोः व्यापकत्वम् अर्थः इति प्रसिद्धः। यथा अस्माकं यत्र यत्र धूमः तत्र तत्र बह्निः नियत साहचर्यं व्याप्तिः इति साहचर्यं नियम साहचर्यं व्याप्य नियम साहचर्यं व्याप्ति तदा नियमपदस्य तत्र व्यापकत्वमर्थः तत्र अस्माकं तत्र न्यायग्रन्थे तथा च अत्र टीकादिषु अयं खलु प्रसिद्धः नीयपूर्वकयम धातोः व्यापकत्वार्थः। तथा च अत्र या व्यापकता भवति सा यत्किञ्चित् व्याप्यता निरूपिता भवति इत्याकाङ्क्षायाम् अस्माकम् आचार्येण श्रीमता नागोजिभट्टेन लिखितं लघुशब्देन्दुशेखरे यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थिति सो अर्थः प्रातिपदिकार्थः। तस्य तावत् अस्माकं यदा
तदानीम् अस्य समन्वयः सामान्यतया आचार्यैः तत्र तत्र टीकाकृतिभिः एवं लिखितः प्रातिपदिक उच्चारणश्च व्याप्यता निरूपितया व्यापकता तादृशव्यापकतावद् उपस्थितिविषयीभूतोऽर्थः प्रातिपदिकार्थः भवति। तदानीम् एकः तत्र आशङ्का आगच्छति, सामान्यतया अस्माकं प्रातिपदिक इति अस्माकं शब्दः शब्दस्य समवायेन आश्रयः नैयायिकरीत्या आकाशः आकाशदेशः शब्द इति भाष्यकारेण अपि अयम् अर्थः उक्तः, तेन समायाति अस्माकं मतेपि शब्दस्य आश्रयः आकाशः इति कृत्वा तदानीं ब्रूमः समवायेन शब्दः आकाशे तिष्ठति, तथा च उपस्थितिः सा अस्माकम् आत्मनि वर्तते। उभयोः ऐकाधिकरणं नास्ति, एकाधिकरणवर्तमानपदार्थयोः एव परस्पर व्याप्य व्यापक भावः भवति। इदन्तु इदानीं विभिन्नाधिकरणे वर्तमानयोः पदार्थयोः कथं खलु व्याप्य व्यापक भावः स्यात्? यतो हि अस्माकं तदानीं वयं ब्रूमः स्वजन्य श्रावण प्रत्यक्ष समवायित्व संबंधेन अस्माकं प्रातिपदिकम् आत्मनि नात्र व्याप्यतावच्छेदकः सम्बन्धः, तत्र समवाय सम्बन्धः। यथा पर्वतो वह्निमान् धूमात् इत्यत्र वह्नि धूमयोर्मध्ये यः व्याप्यव्यापकभावः सा संयोगघटितः व्याप्यव्यापकभावः। अन्यथा अस्माकं धूमः समवायेन धूमावयवे तिष्ठति, तत्र वह्निः न तिष्ठति। यतो हि व्यापकस्य सामान्यतया लक्षणं व्याप्यसमानाधिकरण अत्यन्ताभाव अप्रतियोगित्वं। व्याप्यो तत्र धूमः, व्याप्यस्य अधिकरणं समवायेन धूमावयवः, तन्निष्ठात्यन्ताभावः मिलति। तत्र बन्धिर्नास्ति प्रतीतिसाक्षिकः या भावः तदभावी प्रतियोगी बन्हि अप्रतियोगी साध्यं न जातं। धूमबन्हि धूमयोर्मध्ये तत्र बन्हि निरूपिता व्याप्ति धूमेन स्यात्, तथा च धूम बन्हि निरूपिता व्याप्यतः धूमेन स्यात्। यथा तत्र व्याप्यतावच्छेदक एवं च व्यापकतावच्छेदकयोर्मध्ये संयोगः तत्र हेतुतावच्छेदकसम्बन्धेन व्याप्यतावच्छेदकसम्बन्धेन कल्पितः, तथैव अत्रापि समवाय अथ च अस्माकं शुद्धसमवाययोः उभयोः उपस्थिति तथा च शब्दसमवायस्य भिन्नभिन्नशब्दस्य भिन्नाधिकरणवर्तमानत्वात् व्यापव्यापकभावो न भविष्यति। व्यापव्यापकभावरक्षणाय अत्र वयं कल्पयामः, अत्र यः व्याप्यतावच्छेदकसम्बन्धः न तत्र शुद्धसमवायसम्बन्धः, अपि तु अस्माकं कः सम्बन्धः कल्पनीयः? तदानीं स्वजन्यश्रावणप्रत्यक्ष समवायित्वसम्बन्धः कल्पनीयः। स्वपदेन तत्र अस्माकं प्रातिपदिकं तदजन्य यद् उच्चरित प्रातिपदिकं ग्राह्यं तज्जन्यं यत् श्रावणप्रत्यक्ष श्रोतर्यात्मनि तस्य श्रावणप्रत्यक्ष समवायी वर्तते आत्मा। स्वजन्य श्रावणप्रत्यक्ष समवायित्वसम्बन्धः सम्बन्धेन उच्चरित प्रातिपदिकं तस्मिन् आत्मनि तिष्ठति, तत्रैव समवायेन अस्माकम् उपस्थितिः वर्तते इति कृत्वा एकाधिकरणवृत्तयोः तत्र व्यापव्यापकभावः भवति। यः खल नियमः सः नियमः रक्षितः भवति। तथा च अत्र व्याप्यपदेन किङ्ग्राह्यम् उच्चरित प्रातिपदिकं तस्य अधिकरणम् इदानीं स्वजन्यश्रावणप्रत्यक्षसमवायित्वसम्बन्धेन आत्मा तस्मिन् आत्मनि यथा स्वपदेन प्रातिपदिकसंज्ञकं रामिति गृहीतं तदा राम इति प्रातिपदिकजन्य श्रावणप्रत्यक्षसमवायित्वसंबन्धेन राम इति प्रातिपदिकसंज्ञकम् आत्मनि तिष्ठति। तत्रैव राम रामत्व पुंस्तत्व पुंस्त्व समवाय एतेषाम् अर्थानाम् उपस्थितिः जायते। एतावतः व्याप्य अधिकरणं यद् वर्तते आत्मा तन्निष्ठः या अत्यन्ताभावः किं गायते? उपस्थितिर्प्रात् राम रामत्व पुंस्त विषयिणी उपस्थितिर्नास्ति इत्यादृशः अभावः न गृहीतुं शक्यः। एवं घटाभावः पटाभावः
तयद घटाभावीय प्रतियोगिता घटे पटाभावीय प्रतियोगिता पटे तयद अप्रतियोगी इदानीम अस्माकं जातं राम रामत्व पुंस्त पुंस्तत्व समवाय विषयणी उपस्थिति तादृश उपस्थिति विषयी भूतोऽर्थः एतेषु उपस्थिति विषयता गच्छति एते प्रातिपदिकार्थ पदेन गृहीता भवन्ति तस्मात् यदस्माकम् आचार्येण तत्र यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः स्वार्थः प्रातिपदिकार्थः उच्चरित प्रातिपदिकनिष्ठ व्याप्यतानुर्व्यापकता उपस्थिति विषयी भूतोऽर्थः प्रातिपदिकार्थः खलु जायते अत्र इदानीम् अस्माकम् आचार्यः प्रातिपदिक तत्र व्यापकत्वस्य व्याप्यत्वंसे नियतसाकाङ्क्षत्वात् इदानीं व्यापकभावः संरक्षितः सम्प्रति चिन्तयति यथास्माकं सिंहो माणवकः अपरः कल्पः इदानीं नियतोपस्थितिका एतस्य सामान्यरूपेण अर्थः सम्पन्नः उच्चरित प्रातिपदिकनिष्ठ व्याप्यतानुवृत्त व्यापकतावद् उपस्थिति विषयी भूतोऽर्थः प्रातिपदिकार्थः इदानीं यथा राम इत्यस्य कृष्ण इत्यस्य प्रातिपदिकसंज्ञा जाता तदनन्तरं ततः प्रथमा गच्छति रामः कृष्णः इत्यादि शब्दाः साधुतां यान्ति परन्तु सिंहो माणवकः सिंहो देवदत्तः इत्यादि शब्दानां कथं तत्र साधुत्वं स्यात् तात्पर्यमस्ति सिंहो माणवकः सिंहो देवदत्तः इत्यत्र सिंह शब्दः कदाचित् देवदत्तत्वावच्छिन्नं देवदत्तपदवाच्यत्वावच्छिन्नम् उपस्थापयति कदाचित् यज्ञपदवाच्यत्वावच्छिन्नम् उपस्थापयति कदाचित् सिंहपदवाच्यत्वावच्छिन्न सिंहार्थम् उपस्थापयति यदा अस्माकं सिंहरूपः यस्मिन् आत्मनि पजन्न श्रावण प्रत्यक्ष समवायत्व संबंधेन सिंह इति प्रातिपदिकं वर्तते तस्मिन् आत्मनि खलु किमस्ति यस्मिन् काले अस्माकं सिंह प्रातिपदिकेन सिंह सिंहत्व पुंस्त पुंस्तत्व एतेषाम् अर्थानाम् उपस्थितिः जाता तदा विषयत्वं तेषु तेषु अर्थेषु वर्तते तथा च सः यदा अस्माकं सिंहत्व सिंह पुंस्त्व पुंस्तत्व यस्मिन् काले उपस्थिति तस्मिन् काले अस्माकं माणवक विषयिणी उपस्थितिर्नास्ति इति कृत्वा व्याप्य समानाधिकरण यः अत्यन्ताभावः माणवक विषयकोपस्थितिर्नास्ति तादृश अभावीय प्रतियोगिता उपस्थितौ आगच्छति अप्रतियोगी न भवति इति कृत्वा अस्माकं व्यापकत्वस्य अर्थात् व्यापकस्य लक्षणं वर्तते तत्र अस्माकं सिंह पद बोध्यानां बोद्धेषु अर्थेषु न गच्छति इति कृत्वा इदानीम् अस्माकम् अव्याप्तिरूपः दोषः सिंह इति प्रातिपदिकात् प्रथमा आनेया वर्तते परन्तु सम्प्रति सिंह शब्दः अनेकान् अर्थान् ब्रवीति ते च सर्वेऽपि अर्थाः न खलु नियतोपस्थितिकाः इति कृत्वा न यत्र लिङ्गग्रहणेन वा वचनग्रहणेन वा परिमाणग्रहणेन वा प्रथमः स्यात् तस्मात् कः उपायः करणीयः इति मनसि आशङ्कां निधाय अस्माकम् आचार्यः लिखति अन्वयानुपपत्तिपूर्विका लक्षणा पदे एव तात्पर्यमस्ति इदानीम् एते अस्माकं सर्वेपि ये अर्थाः कल्पिताः ते सर्वेपि यदा लाक्षणिकाः लक्षणया जायमानाः एते सर्वेपि अर्थाः सन्ति एतेषाम् अर्थानां कथमपि नियततया उपस्थितिर्नास्ति तस्मात् कथयति नियतोपस्थितिरूपः यः प्रातिपदिकार्थः सः तत्र न घटते इति कृत्वा इदानीम् अत्र कल्पनीयं भवति तत्र लक्षणायाः अवसरः आगच्छति यतो हि सिंहो माणवकः इति उच्यमाने न हि माणवकः कथमपि सिंहः भवितुम् अर्हति तदानीं यदा सिंहः न भवितुम् अर्हति तर्हि कथं तत्र अस्माकं
प्रथमः स्यात् तथा च तदानीं कथयन्ति अन्वयानुपत्तिपूर्विका लक्षणा पदे एव। एतस्याः पंक्तेः इदं तात्पर्यं भाति। तत्र तावत् नियतोपस्थितिकः प्राक् इति अनन्तरं इयं या पंक्ति लिखिता वर्तते अन्वयानुपत्तिपूर्विका किं वर्तते लक्षणः पदे एव। एवञ्च लक्षणा पदेव प्रत्युत्पत्ति सर्वत्र शक्यार्थे एव शक्यतावच्छेदक आरोप एव लक्षणेति न लक्ष्य संग्रहः दोषः। अत्र एवं एतस्याः पंक्तेः किं समन्वयः विधेयः किमस्ति अस्माकं सिंहो माणवकः सिंहो यज्ञदत्ता सिंहो ब्रह्मचारी इति उच्यमाने तत्र सिंह लक्षीभूतानाम् अर्थानां किमस्ति अस्माकं नियतः उपस्थितिर्न वर्तते। यदा अस्माकं सिंहपदेन माणवकस्य उपस्थितिः वर्तते तदानीम् अस्माकं तस्य ब्रह्मचारिणः उत वा अपरस्य देवदत्तस्य अर्थस्य उपस्थितिर्न वर्तते इति कृत्वा सिंहरूपः सिंहपदजन्य सिंहप्रातिपदिकजन्य उपस्थितिविषयत्वाभावात् एतेषु किन्न भविष्यति अस्माकं प्रातिपदिकार्थत्वं न गच्छति। तदानीं यल्लक्षणं कृतम् उच्चरित प्रातिपदिक सिंहति प्रातिपदिक तन्निष्ठ व्याप्यता निरूपित व्यापकतावद उपस्थित विषयी भूतोऽर्थः अस्माकं माणवक इत्यादि रूपाः सर्वे अर्थाः न सम्पन्नाः इति कृत्वा किं कल्पनीयं तत्र। अतः अत्र प्रातिपदिकार्थत्वेन भवितव्यं। प्रातिपदिकार्थत्वाभावात् अत्र प्रथमा न स्यात् इत्याकाङ्क्षायाम् अस्माकम् आचार्यः लिखति अन्वयानुपत्तिपूर्विका लक्षणा पदे एव इति ब्रवीति। तथा च पदे एव प्रत्युत्पत्ति सर्वत्र शक्यार्थे एव शक्यतावच्छेदक आरोप एव लक्षणेति न लक्ष्य संग्रहो दोषः। अत्र किमस्ति अस्य अन्वयानुपपत्तिपूर्विका लक्षणा पदे पदपदेन अत्र किं कः अर्थः ग्राह्यः। तदानीं सामान्यतया पदे एतस्य सुबन्ते अन्ते अर्थागच्छति परिनिश्चिते तत्रापि यतोहि अन्येषां मते सुबन्त इति प्राग् वर्तते पदम् अस्माकं नये अन्येषां मते तत्र पदसमूहो वाक्यमिति कृत्वा रामः सिंहः एतेषां पदसमूहत्वात् वाक्यत्वं वर्तते। यतोहि सु एकत्वावच्छिन्ने सक्तं सिंहत्वं सिंहत्वावच्छिन्ने सक्तम् इति कृत्वा सिंह इति प्रातिपदिकमपि पदं न्यायरीत्या सु इत्यपि पदं तथा च सिंह एतस्य लक्षणः सिंहः इति सुबन्तस्य लक्षणा वा सिंह पदघटिकीभूतस्य तत्र सिंह इति प्रातिपदिकस्य वा लक्षणा इति द्वौ पक्षौ अत्र भवतः। एकः पक्षः यस्य मते इदम् अस्माकं सिंहः इति वाक्यं तन्मते किमस्ति सिंहः अवयवभूतस्य एतत् प्रकृतिप्रत्यय अवयव इति रीत्या मया अवयवशब्दस्य प्रयोगः तत्र सिंहः इत्यत्र सु यः वर्तते तस्य प्रत्ययस्य या प्रकृतिः सिंह तस्यैव लक्षणः इति एकः कल्पः। यतोहि वाक्ये लक्षणा नास्ति शक्य संबंधः लक्षण इति कृत्वा नैयायिकरीत्या वाक्ये शक्तिर्नास्ति शक्त्यभावात् शक्य संबंधः नास्ति शक्य संबंधाभावात् लक्षणा कथं स्यात् इति कृत्वा अत्र सिंह घटकीभूतस्य यद् वर्तते अस्माकं सिंह इति प्रातिपदिकस्य तस्यैव लक्षणा इति कथयन्ति आचार्याः। अतएव तदानीं कथयति प्रातिपद अतएव लिखति विजयाकारः प्रथमा विभक्त्यन् उत्पत्त्यनन्तरं सिंह इति प्रातिपदिकस्यैव
स्वसदसे माणवके लक्षणेति प्रघट्टकार्थः एतस्य प्रघट्टकस्य अयमेव अर्थः इति कल्पयन्ति। तत्र किमस्ति अस्माकम् अयं कल्पः एतावता गतः पदीनां पदावयवभूतस्य अवयवभूताया वर्तते अस्माकं प्रकृति तस्याः प्रकृतेः लक्षणा भवति। लक्षणा कदा भवति तदा एकं तत्र विशेषणं दत्तम् आचार्येण अन्वयानुपपत्तिपूर्विका लक्षणा। अन्वयानुपपत्तिपूर्विका लक्षणा इत्यत्र वर्तते अन्वयोनां सम्बन्धः। उपपत्तिर्नाम अन्वयस्य यः उपपत्तिः यथा अस्माकं गंगायां मीन इति उच्यते। तदानीं किमस्ति मत्स्यः वर्तते गंगायाम्। इदानीं गंगायाः मत्स्य अनेन यः अनेन सह यः वर्तते अस्माकम् आधार आधेय भाव सम्बन्धः तस्य उपपत्तिर्वर्तते। बोधो जायते तत्र गंगायां मत्स्यः इत्युच्यमाने गंगानिष्ठ अधिकरणता निरूपित आधेयतावान् मत्स्यः इत्याकारक अस्माकं अन्वयस्य उपपत्तिः अन्वयः घटते। अर्थात अन्वयस्य परस्परजः वर्तते सम्बन्धः स उपपन्नः वर्तते सः स्पष्टतया अनुभूतः दृश्यते। परन्तु यदा वयं ब्रूमः गंगायां घोषः तदानीं गंगानिष्ठ अधिकरणता निरूपित आधेयतावान् घोषः इति अन्वयः यः आधाराधेय भावरूपाय सम्बन्धः स सम्बन्धः अत्र न उपपन्नः न संगतः वर्तते अपितु अन्वयस्य अनुपपन्नता गता सः सम्बन्धः न उपपद्यते इति कृत्वा अन्वयस्य अनुपत्तिर्जाता अर्थात अन्वयः न जातः इति कृत्वा अन्वयस्य अनुपत्तिः जाता अतः पूर्वम् अन्वयस्य अनुपत्तिर्भवति। तदनन्तरं तत्र गंगायाम् एतद् घटिकीभूतस्य गंगा इति प्रातिपदिकस्य गंगातटे तत्र लक्षणा कर्तव्या भवति। अतः अन्वयानुपत्तिपूर्विका लक्षणा इति एकः कल्पः। सिद्धान्ते भवति तत्र तात्पर्यानुपत्तिपूर्विका लक्षणा भवति पदे। तात्पर्यं नाम वक्तुः इच्छैव तात्पर्यं अथवा तत् प्रतीत जनन योग्यत्वं वा तात्पर्यं तादृशस्य। यतो हि गंगायां घोषा इत्यत्र खलु गंगायाः तत्र यथा तटे लक्षणा अस्माभिः क्रियते तदानीं मनसि एवम् अपि आशङ्कः कस्यचित् भवेत् प्राणिनः जीवस्य सहृदयस्य कथं न तत्र अस्माकं घोषपदस्यैव मत्स्य इत्यत्र लक्षणा करणीया। तदानीं वयं ब्रूमः वक्तुः तात्पर्यमत्र अनुपन्नं यद्यपि घोषपदस्य मत्स्य इत्यत्र लक्षणायां कृतायाम् अन्वयस्य आधारादेव भावस्य तत्र उपपत्तिः संभवति तथापि एतद् न इष्टं वर्तते इति कृत्वा अत्र अन्वयानुपत्तिर्न अन्वयस्य उपपत्तिर्यद्यपि अन्यथा वयं कर्तुं शक्नुमः तथापि अत्र वक्तुः तात्पर्यं किमस्ति वक्ता किं बोधयितुमिच्छति तदानीं वयं ब्रूमः वक्तुः तात्पर्यमस्ति अस्माकं भवनमपि अस्माकं या घोषा आभीरपल्लिविशेषः सोऽपि अत्यन्त पवित्रतमः वर्तते इति तत्र अतिशय पवित्रता द्योतनाय वक्ता खलु एवं उक्तवान्। तादृश वक्तुः तात्पर्य अन्यथानुपत्त्या वयं कल्पयामः गंगा इत्यस्यैव लक्षणा न घोष इत्यस्य लक्षणा तस्मात् अन्वयानुपत्ति पूर्विका लक्षणा एतस्य वाक्यस्य तात्पर्यानुपत्ति पूर्विका लक्षणा। लक्षणा कुत्र भवति इदमेव अस्माकं बीजं वर्तते लक्षणायाः कुत्र लक्षणा भवति तदानीम् अस्माकं लक्षणा अन्वयानुपत्ति पूर्विका। तदानीम् अस्माकं काव्यप्रकाशग्रन्थे अस्मिन् विषये लिखितं मुख्यार्थवादे तद्योगे रूढितो अथ प्रयोजनात् अन्यो अर्थो लक्ष्यते
यत् सा लक्षणा आरोपिता क्रिया। लक्षणा कुत्र करणीया भवति? तदानीं वदति लक्षणया लक्षयितुं। यदा लक्षणा किमपि लक्षयितुं प्रभवति तत्र किं स्यात्? पूर्वं मुख्यार्थस्य बाधः। एवञ्च तद्योगः मुख्यार्थस्य योगः सम्बन्धः उत वा रूढितः अत प्रयोजनात् इति निमित्तद्वयं ब्रवीति। तथा च अस्माकं भाष्यं वर्तते। पुंयोगादाख्यायाम् इति सूत्रे भाष्यकारेण गंगायां घोषः इति प्रयोगः कृतः। कूपे गरकुलम् इति उदाहरणं भाष्यकारेण तत्र लिखितं। तेन किमागच्छति? यतो हि मुख्यार्थाया गंगायाः वर्तते भगीरथखातावच्छिन्न जलप्रवाह रूपः या अर्थः स शक्यार्थः वर्तते। तस्य घोष इत्यनेन साकं तस्य अन्वयः न संभवति। अर्थात् बाधो वर्तते। घोष अर्थात् तत्र गंगानिष्ठ अधिकरणतानुरूपित आधेयतावान् घोषः इत्याकारक तत्र यास्माकं सम्बन्धः तादृश सम्बन्धस्य तत्र किं वर्तते? बाधो वर्तते। बाधा प्रत्यक्षतः बाधा दृश्यते, गंगायां घोषः न संभवति। बाधा यतो हि बाधा सामान्यतया लक्षणं तर्कसंग्रहागतं यस्य साध्याभावसाधकं प्रमाणान्तरेण बाधिसः बाधदोषः उच्यते। एतावता अत्रापि गंगायां घोषः इत्युच्यमाने अस्य प्रमाणान्तरेण आधारादे भावः प्रत्यक्षतः प्रमाणेन अत्र बाधितः वर्तते। तस्मात् इदानीं मुख्यार्थबाधे वर्तते। तथा च इदानीं अस्माकं वर्तद्योगः बाधितस्य पदार्थस्य मुख्यार्थस्य योगे सम्बन्धे सति। तद्योगे अत्र किमस्ति? मुख्यार्थः भगीरथखातावच्छिन्न जलप्रवाहः तस्य योगः वर्तते। सामीप्य रूपः या सम्बन्धः सामीप्य कृतो वा सम्बन्धः सामीप्यं वा सम्बन्धः इति द्वौ पक्षौ अत्र भवतः। सामीप्येन कृतः या संयोग रूपः सम्बन्धः तदानीं कल्पनीयं वा सामीप्येन कल्पितः या आधाराधे भाव रूपः सम्बन्धः इति अपरः कल्पः। तथा च अत्र अस्माकं किमस्ति? मुख्यार्थस्तद्योगे इदानीं मुख्यार्थस्य गंगा अर्थस्य योगे सम्बन्धे सति तद सम्बन्धः साक्षात् सम्बन्धः। तत्र अमुख्येन अमुख्यः गंगाया अर्थात् तट तेन अमुख्येन लक्षणीयेन तटादिना सह सामीप्यादि रूपाया साक्षात् सम्बन्धः सति। तदानीं कुतः लक्षणः? रूढितः अनादिकालतः रूढितानां प्रसिद्धेः प्रयोगप्रवाहात् बहुप्रयोगकालात् इयं प्रसिद्धि वर्तते। तदेक अथवा तत्र कथयति अपरः कल्पः प्रयोजनात् अथवा प्रयोजनात् वा किमपि प्रयोजनं भवति तदानीम् अन्यो अर्थः लक्ष्यते। अन्यः अर्थः अर्थात् वाच्यार्थाया वर्तते या मुख्यार्थः वर्तते। तस्माद् भिन्नः तटादिरूपः यः अर्थः तदानीं कल्पनीयं भवति। मुख्य भिन्नः यः तटादिरूपः अर्थः सा लक्ष्यतेनां प्रतिपाद्यते यया सा वृत्ति लक्षणा उच्यते। अर्थात आरोपिता क्रिया शक्यतावच्छेदकया आरोपः क्रियापदेन तत्र व्यापारः वृत्तित्युच्यते। लक्षणा आरोपिता क्रिया लक्षणा तत्र अस्माकं वर्तते आरोपिता वृत्ति वर्तते। अर्थात यद लक्षणा क्रियादा अन्यो अर्थः यल् लक्ष्यते तद प्रतिपाद्यते सा लक्षणा इति आगच्छति अस्माकम् इति कृत्वा अत्र भवति आरोपिता क्रिया नाम तत्र लक्षणायाः इदं स्वरूपकथनम् आरोपिता क्रिया। अतएव अस्माकं नागेशः अत्र लिखति लक्षणायाः विषये स कथयति तदानीम् अन्वयानुपत्ति पूर्विका लक्षणा पदे एव प्रत्युत्पत्तिः सर्वत्रैव शक्यार्थे एव शक्यतावच्छेदक आरोपेव लक्षणा इति न लक्ष्या संग्रहो दोषः इति उक्तवान्।
तस्मात् अस्माकं या लक्षणा भवति सा कुत्र भवति एवं रीत्या मुख्यार्थवादे तद्योगे रूढितः प्रयोजनात्मा किं भवति अस्माकं लक्षणायाः एतत् फलं वर्तते अर्थात् प्रयोजनाभिसन्धानपूर्वकं तदा अर्थात् तत्र किमपि प्रयोजनं तदानीम् अस्माकं लक्षणा कर्तव्या प्रयोजनात् इत्यत्र या वर्तते पंचमी तस्याः लवलोपे कर्मण्याधिकरणे अनेन पंचमी कृता अर्थात् प्रयोजनम् अवलोक्य यथा अस्माकं गंगायाः लक्षणा घोषे कृता तत् प्रयोजनं किमस्ति शैत्यपावनाति शयद्योतन करणमेव तत्र प्रयोजनं प्रयोजनात् नाम प्रयोजनम् अवलोक्य प्रयोजनम् उद्दिश्य किं भवति अस्माकं लक्षणा करणीया भवति अतएव यत् अन्वयानुपत्ति लक्षणा इति तु स्थूलदृष्ट्या इदम् अस्माकम् उपलक्षणं तात्पर्यानुपत्ति लक्षणा एतस्य मुख्यस्य बीजस्य उपलक्षणं वर्तते अन्यथा नक्षत्रं दृष्ट्वा वाचं विसृजेत इत्यादि स्थलेषु गंगायां पापी गच्छति इति कथनेन अत्र गंगायां पापी गच्छति नक्षत्र दृष्ट्वा वाचं विसृजेत इत्यादि अन्वया गंगायां पापी गच्छति इत्यत्र पापी इत्यस्य किं कल्पना कर्तव्या भूतपूर्व पापावच्छिन्ने अस्माकं लक्षणा वर्तते अन्यथा अन्वयो वर्तते अत्र लक्षणा न कर्तव्या भविष्यति तस्मात् गंगायाः पदस्य नरकी लक्षणापत्ति यदि अन्वयानुपत्ति लक्षणायाः बीजं भवेत् तदानीं गंगायां पापी गच्छति कदापि पापी गंगायां न गच्छति अपि तु पापी तु नरके गच्छति एतावता गंगा इत्यस्य नरकी लक्षणापत्तिः तस्मात् अन्वयानुपत्ति लक्षणायाः बीजं नास्ति अपि तु अस्माकं लक्षणायाः बीजं वर्तते अस्माकं तात्पर्यानुपत्ति लक्षणाबीजं तत्रापि तत्प्रतिजननयोग्यत्वं तात्पर्यम् एवं एवं रीत्या यदा वयं कल्पयामः ईश्वर अनङ्गीकर्तिमतेऽपि तदानीं तस्मिन् कल्पे पक्षे दोषः नास्ति अतः गंगायां पापी गच्छति इति वाक्यात् नक्षत्रं दृष्ट्वा वाचं विसृजेत यदा केनचित् केनचित् व्रतस्य अनुष्ठानं कृतं केनचित् तदानीं कदा अस्माकं वाक् विसर्जनं करणीयं यदा मौनव्रती वर्तते कश्चन तदानीम् आचार्येण उक्तं नक्षत्रं दृष्ट्वा यदि अस्माकं दिवसे नक्षत्राणां दर्शनं भवति तदानीं तत्र वाचः विसर्जनं न भवति उत्तमा यदा सायंकाले मेघमण्डल आच्छादितकाले नक्षत्राणां दर्शनं न भवति एतावता वाचा उत्सर्जन इति न एवं तत्र नक्षत्रं दृष्ट्वा वाचं विसृजे एतस्य तात्पर्यमस्ति तत्र नक्षत्र पदं नक्षत्र कालं लक्षयति अर्थात यस्मिन् काले अस्माकम् इति नक्षत्रविशेषाः समायान्ति तत्र मण्डले तदानीम् अस्माकम् एतस्य किं भवेत् वाच विसर्जनं भवेत् इति वक्तुः तात्पर्यं दिवसे दर्शनेऽपि वाचः विसर्जनं न भवति सायंकाले मेघाच्छिन्नकाले अदर्शनेऽपि वाचः विसर्जनं भवति तस्माद् वयं कल्पयामः वक्तुः तात्पर्यमेव लक्षणायाः मुख्यं बीजं वर्तते तस्मात् अस्माकम् अत्र सिंहो माळवकः इत्यादि स्थलेषु किमस्ति अस्माकं लक्षणायाः यद् बीजं वर्तते सिंहो माळवकः इत्यत्र यतो हि शक्यार्थः लक्षणा कदा भवति यतो हि क्रमः पूर्वं प्रातिपदिकसंज्ञा भविष्यति अर्थवत्वात् तदनन्तरं प्रातिपदिकत्वात् पद भविष्यति अपदन्न प्रयुञ्जीत इति भाष्यप्रामाण्यात् पदोत्तरकाले एवञ्च माळवक इस पदस्यापि पूर्वं प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुविभक्ति आगच्छति सिंहः इति पूर्वम् अस्माकं सिद्धं भवति माळवक इति सिद्धं भवति इदानीम् अपदन्न इति रीत्या पदस्य प्रयोगः कल्पनीयः तदानीं पदप्रयोगे सति उभयोः पदयोः तत्र किं भविष्यति शक्तिज्ञानसहकृत पदार्थ उपस्थिति जाता
तथा च सिंह शब्दः सिंह सिंहत्वं पुंस्त पुंस्तत्व रूपम् अर्थम् उपस्थापयति। मालवक इति मालवकत्व मालवक पुंस्त्व पुंस्तत्व समवाय इतेषाम् अर्थानाम् उपस्थापकः भवति। इदानीं सिंहमालवकयोः यदा अस्माकम् अन्वयः कालः आगच्छति तदानीम् उभयोः पदार्थयोपस्थितिः वर्तते। तदानीं पदार्थोपस्थितिद्वारा इदानीं वाक्यार्थः खलु संसर्गः भवति। तदानीं परस्पर उभयोः पदार्थयोः अन्वयकाले किं भवति अस्माकम् अन्वयस्य अनुपन्नता जाता। इदानीं सिंहमालवकयोः अन्वयः न संभवति इति कृत्वा अभेदान्वयः बाधितः वर्तते। तत्र कथं तत्र सिंहः इदानीं सिंहपदवाच्यः मालवकः अयं मालवकः अयं ब्रह्मचारी वर्तते सः सिंहो वर्तते। एतस्य तात्पर्यं कौर्याति सय गुणवत्वात् सिंहः अयं सिंहसदृशोऽयं मालवकः इति वक्तुः तात्पर्यम्। तथा च सिंह एतेषाम् अर्थानां पश्चात् यदा उपस्थितिः जाता उभयोः पदार्थयोरुपस्थितिः एवञ्च अन्वयकाले यदा उभयोः अन्वयः करणीयः तस्मिन् काले अन्वयः न संभवति अभेदान्वयः इति कृत्वा अन्वयस्य अनुपत्तिर्जाता। तस्मात् इदानीम् अस्माकं लक्षणा करणीया। यदा अस्माकं लक्षणा यस्मिन् काले क्रियते तदानीम् अस्माकं सिंहः इति सिंह प्रातिपदिकात् प्रथमा आगतवती वर्तते। तदनन्तरं पदान्तरेण सह प्रयोगः वर्तते। पदार्थस्य उपस्थितिर्भवति। तदनन्तरं तत्र अन्वयानुपत्ति तदनन्तरं लक्ष्यार्थस्य उपस्थिति तदानीं तत्र लक्ष्यार्थस्य अनुसन्धानं तदानीं लक्षणा। अर्थात् प्रथमः पदस्य रचना करणीया पुनः तत् पदप्रयोगः करणीयः पदान्तरेण साकं। तथा तृतीयक्षणे उभयोः पदयोः किं भवेत् उभाभ्यां पदाभ्याम् अर्थविषयेण उपस्थितिर्भवेत् तृतीयक्षणे। तदानीं चतुर्थक्षणे किं भविष्यति अस्माकं तदानीम् अन्वयस्य प्रसन्धानं भविष्यति। तदनन्तरम् अस्माकम् अन्वयः अनुपन्नः भवति पञ्चमक्षणे। तदनन्तरम् अस्माकं लक्ष्यार्थस्य अनुसन्धानं भवति। तदनन्तरं तत्र लक्षणायाः अवसरः आगच्छति इति महान् तत्र कालः एवम् अयं क्रमिकः कालः तत्र चलति। एवं यस्मिन् काले अस्माकं पदस्य साधुत्वं करणीयं प्रातिपदिकोत्तरकाले तदानीम् अस्माकं लक्ष्यार्थस्य उपस्थितिरेव नास्ति। एतावता तदानीम् अस्माकं सिंहशब्दः सिंहत्व पुंस्तत्व एतेषां समवायादीनाम् अर्थानां नियततया व्यापकतया उपस्थापयति। अर्थात् स्वजन्य श्रावण प्रत्यक्ष समवायत्व संबंधेन यस्मिन् आत्मनि सिंह इति प्रातिपदिकं वर्तते तस्मिन्नेव आत्मनि समवायेन सिंहत्व पुंस्तत्व समवाय एतेषाम् अर्थानाम् उपस्थितिः जाता। तदुपस्थिति विषयीभूता एते अस्माकं पंच अर्थाः भवन्ति। तदानीं प्रातिपदिकजन्य नीतोपति विषयीभूतार्थाः इति तादृश अर्थवाचकं प्रातिपदिकं वर्तते अस्माकं सिंह इति प्रातिपदिकं तस्मात् प्रथमा गच्छति। एवञ्च सिंह माणवक इति यदा पुनः सिंह इत्यस्य माणवकेन सह प्रयोगः तदा सिंहो माणवक इति प्रयोगः भवति। इदानीं सिंहशब्दः अन्यतम अर्थमुपस्थापयति बोधयति। कदाचित् सिंहो माळवकः अस्माभिः उच्यते कदाचित् सिंहो देवदत्ता इति उच्यते। तदानीं सिंहशब्दः किं करोति कदाचित् माळवकं ब्रूते कदाचित् सिंहशब्दः अस्माकं गदति देवदत्तं गदति कदाचित् यज्ञदत्तं गदति इति कृत्वा एते सर्वेपि अर्थाः अन्यताः सञ्जाताः। तथापि जातसंस्कारो न निवर्तते इति कृत्वा सख्यार्थमादाय अस्माकं यद् आगता प्रथमा
विभक्ति सः पुनः न निवर्तते जात संस्कारो न निवर्तते यथा भुक्तमन्तं प्रतिमा भुक्ताः किं तेन कृतं स्यात् इति अत्र खलु न्यायः प्रवर्तते। तदेव अस्माकम् आचार्यः ब्रवीति अन्वयानुपत्तिपूर्विका लक्षणा पदेनां तत्र सुबन्ते तत्रापि परिनिष्ठिते तत्रापि पदघटकीभूतस्य प्रकृतरूपस्य प्रातिपदिकस्य एव लक्षणः इति आगच्छति। प्रत्युत्पत्तिः प्रत्ययस्य नाम प्रथमायाः उत्पत्तिः सर्वत्र यत्र यत्र अस्माकं लाक्षणिकस्थलेषु नैव लाक्षणिक स्थल अतिरिक्ते स्थलेपि वाच्य व्यङ्ग्यार्थे स्थलेपि सख्यार्थे इव सर्वत्र अस्माकं सख्यार्थे इव सख्यार्थ विषयक उपस्थितिम् आदाय एव अस्माकं प्रत्यय उत्पत्ति भवति प्रातिपदिकात् प्रत्ययस्य उत्पत्ति भवति। अत्र किमस्ति सर्वत्र सख्यार्थे एव। तदानीं कथयति लक्षणा किं रूपा लक्षणा वर्तते यथा मया अतः आरोपिता लक्षणा क्रिया इति साहित्य ग्रंथे वर्तते काव्य प्रकाशे ताम रीतिम आदाय अत्र लिखति शक्यतावच्छेदक आरोप एव लक्षणा न लक्षा संग्रहः दोषः। नैयायिकानां मते तत्र शक्य संबंधा लक्षणः इतरेषां मते स्वज्ञाप्य संबंधा लक्षणः। अत्र लक्षणा न सत्य संबंधः अपितु लक्षणायाः सत्यतावच्छेदक आरोप एव लक्षणा अस्माकं भवति। अर्थात पूर्वम् अस्माकं सत्ये अर्थे एव साधुत्वं भवति पदान्तर संबंधे सति किं भवति तत्र सत्यतावच्छेदकस्य आरोपः कलनीयः। अर्थात स्वसत्यतावच्छेदक आरोपात्मिका लक्षणा। कुत्र सत्यतावच्छेदकस्य आरोपः करणीयः लक्ष्यार्थे सत्यतावच्छेदक आरोपः करणीयः। यथा अस्माकम् इदानीं सिंहो माणवकः अत्र गौणी लक्षणा वर्तते। अत्र सिंह इत्यस्य यद् सत्यार्थः वर्तते सिंहत्वावच्छिन्न सिंहत्वावच्छिन्नः यः सत्यार्थः तत्र सत्यतावच्छेदक वर्तते सिंहत्वं तस्य सिंहत्वस्यैव अस्माकं स्वप्रकारक विशेष्यतावत्व संबंधेन कुत्र आरोपः करणीयः इदानीं सिंह शब्दस्यैव अस्माकं आरोपः करणीयः वर्तते माणवके करणीयः भवति तथासिति नास्ति कापि अनुपत्तिः। यतोहि अस्माकं सिंहो माणवकः इदानीं सिंहस्य सत्यतावच्छेदकस्य आरोपः माणवके क्रियते तदानीम् आरोपः यतोहि सिंहत्व प्रकारतया इदानीं तत्र भासते तदा माणवकः तत्र विशेष्यता भासते स्वप्रकारक विशेषता संबंधेन अस्माकं तस्य स्वप्रकारकारोप विशेष्यता संबंधेन तस्य प्रकृत्यर्थतावच्छेदक विशिष्टात् किं वर्तते वर्तते अस्माकं प्रकृत्यर्थतावच्छेदक विशिष्टो जाता कः माणवकः जातः। एतावता माणवकः अपि सिंहार्थः संपन्नः तस्मात् तत्र भवति। एवमेव दीपकटीकायां लिखन्ति आचार्याः एवञ्च सत्यतावच्छेदक रूपेण लक्ष्यस्य भानान्न तत्र विभक्त्यर्थानुपत्तिः स्वप्रकारक विशेष्यता स्वप्रकारक आरोप विशेष्यत्व संबंधेन तस्य प्रकृत्यर्थतावच्छेदक विशिष्टात् अतएव गंगायां दोषमीनौ इति प्रयोगोपपत्तिः शक्य लक्ष्यर्थयोः भिन्न रूपेण उपस्थितयोः एक रूपावच्छिन्ने मीन घोषयोः अनन्वयात् द्वन्द्वो दुर्लभः स्यात् इति। तदानीं यतोहि तत्र एवं अस्माकं ग्रन्थकारेण लिखितं किमागतम् अनेन सिंहो माणवकः इत्यत्र स्वप्रकारक सिंहत्व प्रकारक आरोप्य विशेष्यः वर्तते माणवकः। यतो आरोपः कुत्र खलु भवति आरोपस्य सामान्यतया अर्थः आरोप पदार्थः अध्यासः अध्यास पदार्थः अतस्मिन् तद्बुद्धिः। यतोहि
सिंहत्वाभाववती माणवके सिंहत्वावच्छिन्नाया बुद्धिः सास्माकं वास्तविका तसा बुद्धिः वस्तुतः रसं वर्तते तथापि प्रतीतितः सा वर्तते इति कृत्वा इदानीम् अस्माकं माणवके किम् आरोप्यते सिंहत्वम् आरोप्यते अतस्मिन् तद्बुद्धिः वर्तते सिंहत्वाभाववती माणवके सिंहत्व प्रकारकं यत् ज्ञानं तदेव अस्माकम् आरोप विशेषायं खलु वर्तते सिंहो माणवकः इदानीम् अस्माकं सिंहत्वस्य यदा आरोपः माणवके इदानीं माणवकः किन्न ब्रूते माणवकत्वेन आत्मानं न ब्रवीति इदानीं सिंहः सिंहत्ववदभिन्नत्वेन सिंहत्ववदावच्छिन्नाभेदेन माणवकम् उपस्थापयति अर्थात सिंहत्व आरूपे कृते सति माणवके इदानीं सिंहत्वं सिंहरूपेण इव माणवकस्य उपस्थितिर्जाता यतो नियमः वर्तते आरोपस्य अस्माकं खलु तदानीं यदा स्थानपदादेषु नलविदो इत्यत्र शब्दरत्ने तदानीं या अस्माकं भवति स्वा आरोपः यत्र करणीयः तदा आश्रय भूस्वाविरोधि धर्माणां तत्र अभावः भवति तदा तत्र वर्तते इति कृत्वा यथा अस्माकं तदानीं यदा अट्वम् आरोप्यते तदानीम् उरसकेण इत्यत्र स्वतमेव सत्वम् अभिन्नत्वं वर्तते तदा स्थान्यर्थविधानसमर्थस्यैवादेशता इति कल्पे तदानीं स कथयति यः आरोप्यमाणः यस्य आरोपः करणीयः तदया विरुद्धधर्मः स्वाश्रयप्रोक्तकार्याभावस्य अतदेव स्वभावसिद्धत्वात् इति कल्पः वर्तते स्वाश्रय यदानीम् अस्माकम् आरोपणीयः तदा स्वाश्रयप्रोक्तकार्यादेशस्य स्वभावसिद्धत्वात् इदानीम् अस्माकं किम् आरोप्यते सिंहत्वं माणवके आरोप्यते सिंहत्व भिन्नः माणवकत्वधर्मः तत्प्रयुक्तः या भेदः वर्तते सा इदानीम् अपगच्छति इदानीं माणवकः सिंहेव सम्पन्नः स्वाश्रयप्रोक्तकार्यस्य अतिदेव स्वभावसिद्धत्वात् तद्वत् अत्रापि इदानीम् अस्माभिः किम् आरोप्यते तदानीं सिंहत्वारोपे कृते सति तदानीं शक्यता वर्तते सिंहत्वे शक्यतायाः आरोपः वर्तते अस्माकं कुत्र माणवके वर्तते तदेव शक्यतावच्छेदक आरोप एव लक्षणा यद्यपि वैयाकरणनिकाये लक्षणा अप्रसिद्धा शक्ति उच्यते तथापि बहुत्र एवं प्रयोगः कृतः तेन आगच्छति अप्रसिद्ध सर्वे सर्वार्थवाचकाः इति रीत्या सिंहः अपि माणवकं वक्तुमर्हति सिंहत्वेन इति कृत्वा इदानीम् एवं लिखति शक्यतावच्छेदक आरोप एव लक्षणः न लक्ष्यासंग्रहः लक्ष्यस्य अन्यतोपस्थितिकत्वात् तादृश अन्यतोपस्थितिवाचकं यद् वर्तते अस्माकं सिंहादि प्रातिपदिकं ततः प्रथमायाः अनुपत्तिः अव्याप्तिरूपः दोषः नास्ति अपितु इदानीं ततः अपि प्रथमा भविष्यति कुतः सा लक्ष्या अर्थाय आगच्छति सा तु अस्माकं पदान्तरेण सा प्रयोगे कृते सति पश्चात् वाक्यकाले भासते यदा अस्माकं प्रथमायाः आनयनं करणीयं तस्मिन् काले स न भासते इति कृत्वा तदानीं तु नियतोपस्थितिकत्वात् तदा सिंहशब्दात् प्रातिपदिकात् प्रथमा भवत्येव अतएव प्रत्युत्पत्ति सर्वत्र सत्कार्थे एव शक्यतावच्छेदक आरोप एव लक्षणेति न लक्ष्या संग्रहः दोषः दोषो नाम अत्र अव्याप्तिरूपः दोषः नास्ति अत्र किं जायते अस्माकम् इदानीम् अव्याप्तिः न अतः अन्वयानुपत्ति द्वारा लक्षणा संपन्नः तदानीम् अपरः कल्पः अत्र लिखति न दोषः न अव्याप्तिरूपः दोषः पुनः इदानीं कथेत् तटादि शब्दानाम् एवं उपक्रमं कृत्वा लिङ्गग्रहणस्य सार्थकतां वक्तुम् उपक्रमते नियतोपस्थितिक इति प्रातिपदिकलक्षणस्य यद् व्यावर्त्यं
यतो हि प्रातिपदिकार्थः नियतोपस्थितिका इति लक्षणलक्षितः अत्र प्रातिपदिकार्थग्राह्यः। लक्षणस्य प्रयोजनं व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम् इति कृत्वा इदानीं लक्षणस्य समन्वयः विहितः। तत्र कृष्णादि शब्देषु समन्वयः। पुनश्च लक्षणे आगतास्माकं या अव्याप्तिः यदा लाक्षणिकस्थले तस्याः अव्याप्तेः अपि वारणम् इदानीं सम्पन्नम्। अतः लक्ष्यासंग्रहः दोषः नास्ति। इदमस्माकं नियतोपस्थितिका यद प्रातिपदिकार्थस्य लक्षणं तच्च नियतोपस्थितिका प्रातिपदिकार्थ अवच्छेदकावच्छेदेन सर्वस्मिन् लक्ष्ये इदं लक्षणं सुसंगतं भवति। सम्प्रति नियतोपस्थित लक्षणस्य किं व्यावर्त्यं तद व्यावर्त्यं बोधयितुं द्योतयितुम् इदानीम् अस्माकम् आचार्य नागोजी भट्टः गदति। तटादि शब्दानां तत्तत् प्रत्यय समविव्यहारे सकल लिंग बोधकतया न किमपि लिंगम ततो नियतोपस्थितिकम् इति। अस्माकं तटं त्रिषु इति कोशः। तट शब्दः लिंगत्रयं बोधयति। स्त्रीत्वमपि बोधयति, पुंस्त्वमपि बोधयति, नपुंसकत्वमपि बोधयति। अर्थात् एतत् त्रिष्वपि लिंगेषु तट शब्दः शक्तः वर्तते। यदा अस्माकं यस्मिन् आत्मनि विसर्ग समविहार यदा अस्माकं तट इति प्रातिपदिकस्य केनचित् पुरुषेण उच्चारणं कृतं स्वजन्य श्रावण प्रत्यक्ष समवायित्व संबंधेन अयम् अस्माकं तट शब्दः यस्मिन् आत्मनि वर्तते। यदि अयं तट शब्दः विसर्ग समविव्याहितो वर्तते तदानीं तस्मिन् आत्मनि पुंस्त्व विषयणी उपस्थितिर्जाता। तट तटत्व पुंस्त पुंस्तत्व समवाय एतेषाम् अर्थानां तस्मिन् आत्मनि समवायेन उपस्थिति तादुपस्थिति विषयीभूताः एते अर्थाः सन्ति। यतो यस्माकं प्रातिपदिक इदानीं तट प्रातिपदिकनिष्ठ व्याप्यता निरूपित व्यापकतावत् उपस्थिति ग्राह्यः। यस्मिन् आत्मनि तट शब्दः वर्तते विसर्ग समविव्याहितः तट शब्दः तस्मिन् आत्मनि पुंस्त विषयणी उपस्थितिरस्ति परन्तु किन्नास्ति स्त्री विषयणी उपस्थितिर्नास्ति नपुंसकत्व विषयणी उपस्थितिर्नास्ति। तादृश अभावीय प्रतियोगितः तत्तत् लिंग विषयणी उपस्थितौ वर्तते चालनीय न्यायेन। यथा तट शब्दः यदा तटीति उच्यमाने तदानीं स्त्री विषयणी उपस्थिति वर्तते। तटमिति उच्यमाने नपुंसकत्व विषयणी उपस्थिति वर्तते। तटैति उच्यमाने अस्माकं पुंस विषयणी उपस्थिति वर्तते। एवं च यस्मिन् काले पुंस विषयणी उपस्थितिः तस्मिन्नेवात्मनि तस्मिन्नेव काले स्त्री विषयणी उपस्थितिर्नास्ति। एवं च नपुंसकत्व विषयणी उपस्थितिर्नास्ति। एवं एकैकस्य क्रमशः यदा पुंस विषयणी उपस्थितेः अभावः कदाचित् स्त्री विषयणी यः उपस्थिति तस्याः अभावः कदाचित् नपुंसकत्व विषयणी या उपस्थिति तस्याः अभावः वर्तते इति कृत्वा इयम् उपस्थिति अभावीया उपस्थितौ अभावीया प्रतियोगिता आगता। यतो हि व्याप्यसमानाधिकरण अत्यन्ताभाव अप्रतियोगित्वम् अत्र न तिष्ठति प्रतियोगित्वमेव वर्तते इति कृत्वा इयं या उपस्थितिः पुंस्त विषयणी नपुंसकत्व नपुंसक विषयणी स्त्रीत्व विषयणी या उपस्थिति वर्तते सः नियता उपस्थितिर्नास्ति। तस्मात् प्रातिपदिक यास्माकं प्रातिपदिकार्थपदेन नीतोपस्थितिकायाः प्रातिपदिकार्थगृहीतः तादृश लक्षणस्य लक्ष्यं यद् वर्तते व्यावर्त्यतया तत् इदानीम् अस्माकं
तटादि शब्दाः व्यावर्त्य भूताः संजाता। किंच अपरः कल्पः कल्पनीयः यद्यपि अत्र तटतटत्वम् अस्माकं किं वर्तते नियतोपस्थितिकं वर्तते अतएव प्रातिपदिकार्थापेक्षया यत्र लिंगमात्रम् अधिकं भासते इति अग्रे विवरणं वयं कुर्मः। अत्र तटतटत्वं सर्वत्रापि नियतः वर्तते परन्तु पुंस्त्व स्त्रीत्वविषयिणी एवं च नपुंसकत्वविषयिणी उपस्थितिः नियता न जाता। तथैव इदानीम् एते आचार्याः अत्र निरूपयन्ति तटादि शब्दानाम् अर्थात् अन्यत लिंगक शब्दानां तटादि शब्दानां तत्तत् प्रत्यय समविव्यहारे तत्र विसर्ग प्रत्यय विसर्ग रूप प्रत्यय समविव्यहारे अम प्रत्यय समविव्यहारे एवं च नीप प्रत्यय समविव्यहारे सकल लिंग बोधकतया सकलनां त्रयाणां लिंगानां अनेन तट शब्देन बोधो जाय अतः सकल लिंग बोधकतया न किमपि लिंगम ततः तट शब्दात् नियतोपस्थितिकम लिंगम न नियतोपस्थितिकम न व्यापकोपस्थितिकम जातम तस्मात् अयं नः प्रातिपदिकार्थः प्रातिपदिकार्थ कः न प्रातिपदिकार्थः लिंग मात्र न प्रातिपदिकार्थः तट तटत्वं नियतं वर्तते तावान् अंशः अस्माकम् अस्ति प्रातिपदिकार्थः। अतएव कथयति तटादि शब्दानां तत्तत् प्रत्यय समविव्यहारे सकल लिंग बोधकतया किमपि इदानीं किं लिंगं ततो नियतोपस्थितिकं न अतः न तद्बुद्धलिंगस्य अत्र तट तद्बुद्धनां तटादि शब्दबोध्यस्य लिंगस्य तटादि शब्दजन्य ज्ञान विषयी भूतस्य लिंगस्य अत्र अस्मिन् सूत्रे प्रातिपदिकात् लिंग परिमाण वचन मात्रे सूत्रे प्रातिपदिकार शब्देन ग्रहणम् प्रातिपदिकार शब्देन अतः प्रातिपदिकार्थ शब्दजन्य ग्रहणं न गृह्यते यत् तद् ग्रहणं बोध विषयः प्रातिपदिकार्थ पदजन्य बोध विषयत्वेन अत्र न तत्पदबोध्यलिंगस्य बोधो जायते तस्य व्यभिचरितत्वात् अतः लिंगग्रहणम् इति भावः। प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे लिंगग्रहणं कृतम् इति ब्रवीति यतो हि प्रातिपदिकार्थ पदेन एतस्य ग्रहणं न भवति। सामान्यतया सिंहो माणवक इत्यत्र यः प्रसंगागता आसीत् प्रातिपदिक जन्य शक्ति विषयी भूतार्थः केचन आचार्याः वदन्ति तत्र शक्ति स्थाने वृत्तिः कल्पनीया तर्हि प्रातिपदिक शक्ति विषयी भूतः एतस्य स्थाने प्रातिपदिक वृत्ति विषयी भूतोऽर्थः संग्रह तदानीम् अस्माकं किमस्ति एतस्यापि तत्र प्रवेशो भवति लक्षणायाः पृथक्तया विवरणं न कर्तव्यम्। अयमपि एकः कल्पः अस्माकम् आचार्यैः कल्पितः वर्तते। इदानीम् अस्माकं प्रातिपदिकार्थ शब्देन लिंगग्रहणं न भवति एतावतः लिंगग्रहणं तत्र लिंग प्रातिपदिकार्थ अपेक्षया लिंगस्य आधिक्येपि तत्र यथा प्रथमा स्यात् तदर्थमस्माकं किं ग्रहणं कर्तव्यं सूत्रे प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे लिंगग्रहणं कर्तव्यम्। इदमेव बोधयितुम् इमां पंक्तिं लिलेख आचार्यः तटादि शब्दानां तत्तत् प्रत्यय समविव्यहारे सकल लिंग बोधकतया न किमपि लिंगं ततः तटादि शब्दात् नियतोपस्थिति विषयकं न जातम् अतः न तद्बोध्यलिंगस्य तद्बोधनां तटादि शब्दबोधलिंगस्य अस्मिन् सूत्रे प्रातिपदिकार्थ शब्देन ग्रहणं न भवति अतः लिंगग्रहणं कृतं भगवता श्रीमता पाणिनिना स्वस्तुकीये सूत्रे प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथमा इत्यत्र लिंगग्रहणम् आवश्यकम्
प्रातिपदिकार्थापेक्षया यत्र लिंगम मात्रम अधिकं भासते ततः प्रातिपदिकार्थे प्रथमा इति करणाय लिंगग्रहणम् आवश्यकम् इत्युक्त्वा अहं विरमामि।